श्री बगला प्रत्यङ्गिरा कवचम्। अस्य श्री बगला प्रत्यङ्गिरा मन्त्रस्य नारद ऋषिः, चिष्टुप् छन्दः, प्रत्यङ्गिरा देवता, ह्रीं बीजं, ह्रूं शक्तिं, ह्रीं कीलकं, मम शत्रुनाशने विनियोगः। मन्त्रः ॐ प्रत्यङ्गिरायै नमः। प्रत्यङ्गिरे सकलकामान् साधय मम रक्षां कुरु कुरु सर्वान् शत्रून् खादय खादय मारय मारय घातय घातय। ॐ ह्रीं फट् स्वाहा। कवचं ब्राह्मिणी स्तम्भिनी देवी क्षोभिनी मोहिनी तथा संहारिणी द्राविणी च जृम्भिणी रौद्ररूपिणी इत्यष्टौ शक्तयो देवी शत्रुपक्षे नियोजिताः धारयेत् कण्ठदेशे च सर्वशत्रुविनाशिनी। ॐ ह्रीं ब्राह्मिणी मम शत्रून् भ्रामय भ्रामय। ॐ ह्रीं स्वाहा। ॐ ह्रीं स्तम्भिनी मम शत्रून् स्तम्भय स्तम्भय। ॐ ह्रीं स्वाहा। ॐ ह्रीं क्षोभिनी मम शत्रून् क्षोभय क्षोभय। ॐ ह्रीं स्वाहा। ॐ ह्रीं मोहिनी मम शत्रून् मोहय मोहय। ॐ ह्रीं स्वाहा। ॐ ह्रीं संहारिणी मम शत्रून् संहारय संहाय। ॐ ह्रीं स्वाहा। ॐ ह्रीं द्राविणी मम शत्रून् द्रावय द्रावय। ॐ ह्रीं स्वाहा। ॐ ह्रीं जृम्भिणी मम शत्रून् जृम्भय जृम्भय। ॐ ह्रीं स्वाहा। ॐ ह्रीं रौद्री मम शत्रून् सन्तापय सन्तापय। ॐ ह्रीं स्वाहा। फलश्रुतिः इयं विद्या महाविद्या सर्वशत्रुनिवारिणी धारिता साधकेन्द्रेण सर्वान् दुष्टान् विनाशयेत्। त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् स्थिरमानसः न तस्य दुर्लभं लोके कल्पवृक्ष इव स्थितिः। यं यं स्पृशति हस्तेन यं यं पश्यति चक्षुषा स एव दासतां याति सारात् सारमिमं मनुम्। इति श्रीरुद्रयामाले शिवपार्वती संवादे श्रीबगला प्रत्यङ्गिरा कवचम्।